अथ शिवशक्तिकृतगणेश स्तोत्रम्। श्रीशिवशक्ति उवाच। नमस्ते गणनाथाय गणानां पतये नमः। भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक। स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च। नाभिशेषाय देवाय धुण्डिराजाय ते नमः। वरदाभयहस्ताय नमः परशुधारिणे। नमस्ते श्रेणिहस्ताय नाभिशेषाय ते नमः। अनामयाय शर्वाय सर्वपूज्याय ते नमः। सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च। ब्रह्माभ्यो ब्रह्मदात्रे च गजानन नमस्तु ते। आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः। मात्रै पित्रै च सर्वेषां हेरम्बाय नमो नमः। अनादये च विघ्नेश विघ्नकर्ते नमो नमः। विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तु ते। त्वदीयभक्तियोगेन योगी साहा शान्तिमागतः। किं स्तवो योगरूपं तं प्रणमावश्य विघ्नपं। तेन तुष्टो भव स्वामिन्नित युक्त्वां तं प्रणेमतुः। तावुत्थाप्य गणाधीश उवाचौ तौ महेश्वरौ। श्रीगणेश उवाच। भवत्कृतमिदं स्तोत्रं मम भक्तिर्विवर्धनं। भविष्यन्ति च सौख्यस्य पठते शृण्वते प्रदं। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। श्रीशिवशक्ति उवाच। नमस्ते गणनाथाय गणानां पतये नमः। भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक। स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च। नाभिशेषाय देवाय धुण्डिराजाय ते नमः। वरदाभयहस्ताय नमः परशुधारिणे। नमस्ते श्रेणिहस्ताय नाभिशेषाय ते नमः। अनामयाय शर्वाय सर्वपूज्याय ते नमः। सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च। ब्रह्माभ्यो ब्रह्मदात्रे च गजानन नमस्तु ते। आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः। मात्रै पित्रै च सर्वेषां हेरम्बाय नमो नमः। अनादये च विघ्नेश विघ्नकर्ते नमो नमः। विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तु ते। त्वदीयभक्तियोगेन योगी साहा शान्तिमागतः। किं स्तवो योगरूपं तं प्रणमावश्य विघ्नपं। तेन तुष्टो भव स्वामिन्नित युक्त्वां तं प्रणेमतुः। तावुत्थाप्य गणाधीश उवाचौ तौ महेश्वरौ। श्रीगणेश उवाच। भवत्कृतमिदं स्तोत्रं मम भक्तिर्विवर्धनं। भविष्यन्ति च सौख्यस्य पठते शृण्वते प्रदं। भुक्तिमुक्तिप्रदं चैव। पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। श्रीशिवशक्ति उवाच। नमस्ते गणनाथाय गणानां पतये नमः। भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक। स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च। नाभिशेषाय देवाय धुण्डिराजाय ते नमः। वरदाभयहस्ताय नमः परशुधारिणे। नमस्ते श्रेणिहस्ताय नाभिशेषाय ते नमः। अनामयाय शर्वाय सर्वपूज्याय ते नमः। सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च। ब्रह्माभ्यो ब्रह्मदात्रे च गजानन नमस्तुते। आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः। मात्रै पित्रै च सर्वेषां हेरम्बाय नमो नमः। अनादये च विघ्नेश विघ्नकर्ते नमो नमः। विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तु ते। त्वदीयभक्तियोगेन योगी साहा शान्तिमागतः। किं स्तवो योगरूपं तं प्रणमावश्य विघ्नपं। तेन तुष्टो भो स्वामिन्नित युक्त्वां तं प्रणेमतुः। तावुत्थाप्य गणाधीश उवाचौ तौ महेश्वरौ। श्रीगणेश उवाच। भवत्कृतमिदं स्तोत्रं मम भक्तिर्विवर्धनं। भविष्यन्ति च सौख्यस्य पठते शृण्वते प्रदं। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। श्रीशिवशक्ति उवाच। नमस्ते गणनाथाय गणानां पतये नमः। भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक। स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च। नाभिशेषाय देवाय धुण्डिराजाय ते नमः। वरदाभयहस्ताय नमः परशुधारिणे। नमस्ते श्रेणिहस्ताय नाभिशेषाय ते नमः। अनामयाय शर्वाय सर्वपूज्याय ते नमः। सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च। ब्रह्माभ्यो ब्रह्मदात्रे च गजानन नमस्तु ते। आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः। मात्रै पित्रै च सर्वेषां हेरम्बाय नमो नमः। अनादये च विघ्नेश विघ्नकर्ते नमो नमः। विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तु ते। त्वदीयभक्तियोगेन योगी साहा शान्तिमागतः। किं स्तवो योगरूपं तं प्रणमावश्य विघ्नपं। तेन तुष्टो भो स्वामिन्नित युक्त्वां तं प्रणेमतुः। तावुत्थाप्य गणाधीश उवाचौ तौ महेश्वरौ। श्रीगणेश उवाच। भवत्कृतमिदं स्तोत्रं मम भक्तिर्विवर्धनं। भविष्यन्ति च सौख्यस्य पठते शृण्वते प्रदं। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। श्रीशिवशक्ति उवाच। नमस्ते गणनाथाय गणानां पतये नमः। भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक। स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च। नाभिशेषाय देवाय धुण्डिराजाय ते नमः। वरदाभयहस्ताय नमः परशुधारिणे। नमस्ते श्रेणिहस्ताय नाभिशेषाय ते नमः। अनामयाय शर्वाय सर्वपूज्याय ते नमः। सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च। ब्रह्माभ्यो ब्रह्मदात्रे च गजानन नमस्तु ते। आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः। मात्रै पित्रै च सर्वेषां हेरम्बाय नमो नमः। अनादये च विघ्नेश विघ्नकर्ते नमो नमः। विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तु ते। त्वदीयभक्तियोगेन योगी साहा शान्तिमागतः। किं स्तवो योगरूपं तं प्रणमावश्य विघ्नपं। तेन तुष्टो भव स्वामिन्नित युक्त्वां तं प्रणेमतुः। तावुत्थाप्य गणाधीश उवाचौ तौ महेश्वरौ। श्रीगणेश उवाच। भवत्कृतमिदं स्तोत्रं मम भक्तिर्विवर्धनं। भविष्यन्ति च सौख्यस्य पठते शृण्वते प्रदं। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। श्रीशिवशक्ति उवाच। नमस्ते गणनाथाय गणानां पतये नमः। भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक। स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च। नाभिशेषाय देवाय धुण्डिराजाय ते नमः। वरदाभयहस्ताय नमः परशुधारिणे। नमस्ते श्रेणिहस्ताय नाभिशेषाय ते नमः। अनामयाय शर्वाय सर्वपूज्याय ते नमः। सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च। ब्रह्माभ्यो ब्रह्मदात्रे च गजानन नमस्तु ते। आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः। मात्रै पित्रै च सर्वेषां हेरम्बाय नमो नमः। अनादये च विघ्नेश विघ्नकर्ते नमो नमः। विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तु ते। त्वदीयभक्तियोगेन योगी साहा शान्तिमागतः। किं स्तवो योगरूपं तं प्रणमावश्य विघ्नपं। तेन तुष्टो भव स्वामिन्नित युक्त्वां तं प्रणेमतुः। तावुत्थाप्य गणाधीश उवाचौ तौ महेश्वरौ। श्रीगणेश उवाच। भवत्कृतमिदं स्तोत्रं मम भक्तिर्विवर्धनं। भविष्यन्ति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। श्रीशिवशक्ति उवाच। नमस्ते गणनाथाय गणानां पतये नमः। भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक। स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च। नाभिशेषाय देवाय धुण्डिराजाय ते नमः। वरदाभयहस्ताय नमः परशुधारिणे। नमस्ते श्रेणिहस्ताय नाभिशेषाय ते नमः। अनामयाय शर्वाय सर्वपूज्याय ते नमः। सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च। ब्रह्माभ्यो ब्रह्मदात्रे च गजानन नमस्तु ते। आदिपूज्याय ज्येष्ठाय ज्येष्ठराजाय ते नमः। मात्रै पित्रै च सर्वेषां हेरम्बाय नमो नमः। अनादये च विघ्नेश विघ्नकर्ते नमो नमः। विघ्नहर्ते स्वभक्तानां लम्बोदर नमोऽस्तु ते। त्वदीयभक्तियोगेन योगी साहा शान्तिमागतः। किं स्तवो योगरूपं तं प्रणमावश्य विघ्नपं। तेन तुष्टो भव स्वामिन्नित युक्त्वां तं प्रणेमतुः। तावुत्थाप्य गणाधीश उवाचौ तौ महेश्वरौ। श्रीगणेश उवाच। भवत्कृतमिदं स्तोत्रं मम भक्तिर्विवर्धनं। भविष्यन्ति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा धनधान्यादिकं सर्वं लभते तेन निश्चितम्। इति शिवशक्तिकृत गणेशस्तोत्रं सम्पूर्णम्।